इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। भारतीय अन्तरिक्ष अनुसन्धान संघटनम् अद्य रात्रौ श्रीहरिकोटातः उपग्रहद्वयं प्रक्षेपयिष्यति। भारतेन अत्युत्तम लक्ष्यं सम्प्राप्य वैदेशिक मुद्रा विनिमयकोषः $700 बिलियन परिमितः सञ्जातः। अनेनैव सह वैश्विकस्तरे भारतस्य स्थानं चतुर्थं सञ्जातम्। भारतीय ऋतुविज्ञान विभागेन अद्य श्वश्च जम्मूकश्मीर हिमाचल प्रदेशयोः शीतप्रकोपः अनुमानितः। अपि च क्रीडावार्तासु क्रिकेट निकषस्पर्धायां भारतीयदलं पराभूय 84 धावनाङ्कैः ऑस्ट्रेलियादेशेन जयो लब्धः। हॉकी इण्डिया लीग इत्याख्यायां क्रीडामालायां राउरकेलायाः बिरसामुण्डा हॉकी क्रीडाङ्गणे अद्य सन्ध्यायां यूपी रुद्राज इति दलस्य सामुख्यं वेदान्त कलिंगा लान्सर्स इति दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। भारतीयान्तरिक्षानुसन्धान संघटनम् अद्य रात्रौ श्रीहरिकोटातः उपग्रहद्वयं प्रक्षेपयिष्यति। यद्धि अन्तरिक्षयानानां डॉकिंग इति संयोजनम् अनडॉकिंग इति वियोजनं च करिष्यति, येन भारतदेशः विश्वस्य चतुर्थः देशो भविष्यति यो हि उपलब्धिम् इमं प्राप्तवान्। इसरो इत्येतस्य PSLV इति वॉर हॉर्स रॉकेट पोलर इति उपग्रह प्रक्षेपण यानम् उपग्रहद्वयं SDX-01 SDX-02 इति 670,400 किलोमीटर परिमितायां वर्तुलाकार कक्षायां स्थापयिष्यति। स्पेडेक्स इति अभियानं भारतस्य भविष्यत्कालिकानाम् अन्तरिक्षान्वेषण प्रयासानां कृते आधारशिलात्वेन भविष्यति इति अपेक्षास्ति। भारतीयाः चन्द्रमसि इति लक्ष्यमधिकृत्य भारतीयान्तरिक्षस्थानकं चन्द्रमसः अन्तरिक्षयात्रिणः अवरोहणे अपि समर्थाः भविष्यन्ति इत्यपेक्षते। केवलं अमेरिका, रूस, चीनदेशाः एव अन्तरिक्ष डॉकिंग इत्येतस्यां प्रौद्योगिक्यां निपुणतां प्राप्तवन्तः। अभियानस्यास्य मुख्योद्देश्यम् अन्तरिक्षयानेषु विद्युतशक्ति हस्तान्तरणस्य प्रदर्शनमपि वर्तते। भारतेन अत्युत्तम लक्ष्यं सम्प्राप्य वैदेशिक मुद्रा विनिमयकोषः $700 बिलियन परिमितः सञ्जातः। अनेनैव सह वैश्विकस्तरे भारतस्य स्थानं चतुर्थं सञ्जातम्। आहत्य गत दशाब्दे 14-24 काले प्रत्यक्ष वैदेशिक विनिवेशः प्रायशः $9.7 बिलियन सञ्जातोऽस्ति। अस्मद्वार्ताहरेण प्रोक्तं यत् वैश्विक प्रतिस्पर्धीति सूचकाङ्के 14-2000 वर्षे भारतस्य स्थानं यत्र 71तमम् आसीत् तत्रैव 18-2000 वर्षे स्थानमिदं वरिवर्ध्य 39तमम् अभवत्। इदं हि आधारभूत संरचनाम्, आपणस्य स्थितिं, नवाचारे वृद्धिं च प्रदर्शयति। केन्द्रीय वित्त मन्त्री निर्मला सीतारामन इत्येषा अद्य नवदिल्ल्याम् उद्योगप्रतिनिधिभिः सह आगामिनः आयव्यय संकल्पना प्रपत्रात् पूर्वं पञ्चमस्य परामर्शपूर्वकस्य उपवेशनस्य अध्यक्षतां कृतवती। एतस्मिन् विहितोपवेशने वित्त, निवेश, सार्वजनिक परिसम्पत्ति प्रबन्धनानि समेत्य अनेकेषां विभागानां सचिवाः, उद्योगान्तरिक व्यापार संवर्धन विभागस्य, केन्द्रप्रशासनस्य च मुख्यार्थिक परामर्शदाः च सहभागं कृतवन्तः। आगामिने वित्तवर्षाय केन्द्रीय आयव्यय संकल्पना प्रपत्रं 25-2000 वर्षे संसदि प्रस्तोष्यते इति आशास्यते। एतद्धि वित्तमन्त्रिणः निर्मला सीतारामन इत्येतस्याः नैरन्तर्येण अष्टमम् आयव्यय प्रपत्रं भविष्यति। राष्ट्रिय कैडेट कोर इत्येतस्य 25-2000 गणतन्त्रदिवसशिबिरम् अद्य नवदिल्ल्याः करियप्पा परेड ग्राउण्ड इत्यत्र सर्वधर्मपूजया सह समारब्धम्। एकमासपर्यन्तं प्रचल्यमाने एतस्मिन् शिबिरे समेषाम् 28 राज्यानाम् 8 केन्द्रशासितप्रदेशानां च आहत्य 61,300 संख्यकाः कैडेट इति स्वयंसेविनः प्रशिक्षवः भागं गृह्णन्ति। येषु 17,900 बालिकाः अपि सोत्साहं भागं स्वीकुर्वन्ति। अस्य गणतन्त्रदिवस शिबिरस्य मूलोद्देश्यं सहभागीषु कैडेट इत्येतेषु प्रशिक्षार्थीषु देशभक्तेः, अनुशासनस्य, नेतृत्वगुणस्य च गहनतया प्रवर्तनमिति वर्तते।
अयं वार्षिक कार्यक्रमस्य कैडेट इत्येतेषां प्रशिक्षणार्थं सांस्कृतिक क्रियाकलापेषु समाजसेवा उपक्रमेषु च भागं ग्रहीतुं बहुमूल्ययुतान् अवसरान् प्रदातुं मञ्चत्वेनापि कार्यं करोति, येन हि ऐक्यस्य गौरवस्य च पोषणं भवति। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। केन्द्रीय गृहमन्त्री अमित शाहः अद्य आरभ्य गुजरात राज्यस्य द्विदिवसीय यात्रारतोऽस्ति। अद्य श्री शाहः गुजरातस्य वलसाड जनपदस्य श्रीधरमपुरतीर्थे श्रीमद् राजचन्द्र मिशन इत्येतस्य वार्षिकोत्सवस्य समापन समारोहावधौ महामस्तकाभिषेक समारोहे भागं गृहीतवान्। एतस्मिन् समारोहे गुजरातस्य वित्तोर्जा मन्त्री कनुभाई देसाई, गृहराज्यमन्त्री हर्ष संघवी च सम्मिलितौ अभवताम्। विदेशमन्त्री डॉ एस जयशंकरः अद्यारभ्य कतरदेशस्य त्रिदिवसीय आधिकारिक यात्रायां भविष्यति। यात्रावधौ असौ कतरदेशस्य प्रधानमन्त्रिणा विदेशमन्त्रिणा च शेख मोहम्मद बिन अब्दुल रहमान बिन जसीम अल थानी इत्यनेन सह मिलिष्यति। विदेशमन्त्रालयेन एकस्यां विज्ञप्तौ उक्तं यत् अनया यात्रया द्वयोः देशयोः द्विपक्षीय सम्बन्धेषु विविध विषयेषु च समीक्षा सुनिश्चितास्ति, यत्र राजनीति, व्यापार, निवेशोर्जा, सुरक्षा, संस्कृतिभिः सह क्षेत्रीयाः अन्ताराष्ट्रियाः च विविधाः पक्षाः सन्नीताः वर्तन्ते। भारतीय ऋतुविज्ञान विभागेन अद्य श्वश्च जम्मू कश्मीर हिमाचल प्रदेशयोः शीतप्रकोपः अनुमानितः। आकाशवाण्या सह विशिष्टे संवादे ऋतुविज्ञान विभागस्य वरिष्ठः वैज्ञानिकः डॉ सोमासेनरायः सूचितवती यत् अद्य पश्चिमोत्तरे भारते कुञ्झटिका सम्भावितास्ति, अपरत्र तटीय तमिलनाडौ तीव्रवृष्टिः अनुमानितास्ति। अत्रावधौ उत्तरप्रदेशे आगामिषु 5 दिवसेषु न्यूनतम तापमाने 6 डिग्री मितं यावत् न्यूनता आगन्तुं शक्यते। तत्रैव पञ्जाब, हरियाणा, चण्डीगढ़, दिल्ली, राजस्थान राज्येषु आगामिनं दिनत्रयं यावत् न्यूनतम तापमाने 4 डिग्री सेल्सियस् मितं यावत् अपचितिः भवितुं शक्यते इति सम्भाव्यते। क्रिकेट निकषस्पर्धायां भारतीयदलं पराभूय 84,100 धावनाङ्कैः ऑस्ट्रेलियादेशेन जयो लब्धः। चतुर्थेयं बॉर्डर गावस्कर ट्रॉफी इत्याख्या निकषस्पर्धा ऑस्ट्रेलियायाः मेलबर्न नगरे क्रीड्यमाना आसीत्, यत्र भारतीयदलं 55,100 धावनाङ्कान् एव समर्जितवत्। अद्य अन्तिमे पञ्चमे च दिवसे भारतीयदलेन जयार्थं 40,30 धावनाङ्काः योजनीयाः आसन्। यशस्वी जायसवालः सर्वाधिकतया 84 धावनाङ्कान् अयोजयत्। ऑस्ट्रेलिया पक्षतश्च पैट कमिन्सः, स्कॉट बलेण्डश्च 3-3 इति क्रमेण 6 क्रीडकान् पातितवन्तौ। अग्रिमा अन्तिमा च निकषस्पर्धा सिडनी नगरे क्रीडिष्यते। हॉकी लीग इंडिया हॉकी लीग इत्याख्यायां क्रीडामालायां राउरकेलायाः बिरसा मुण्डे हॉकी क्रीडाङ्गणे अद्य सन्ध्यायां यूपी रुद्राज इति दलस्य सामुख्यं वेदान्त कलिंगा लान्सर्स इति दलेन सह भविष्यति। क्रीडारम्भः अस्मात् कश्चित् कालानन्तरं सपादष्टवादने भविष्यति। गतरात्रौ सूरमा हॉकी क्लबाख्येन दलेन तमिलनाडु ड्रैगन्स इति दलं पराजितं। ह्यः दिवसारम्भे च शाची रथ बेंगाल टाइगर्स इति दलेन हैदराबाद तूफान इति दलं पराजितम्। अन्ते च मुख्यवार्ताः पुनरेकवारम्। भारतीयान्तरिक्षानुसन्धान संघटनम् अद्य रात्रौ श्रीहरिकोटातः उपग्रहद्वयं प्रक्षेपयिष्यति। भारतेन अत्युत्तमलक्ष्यं सम्प्राप्य वैदेशिक मुद्रा विनिमयकोषः $700 बिलियन परिमितः सञ्जातः। भारतीय ऋतुविज्ञान विभागेन अद्य श्वश्च जम्मू कश्मीर हिमाचल प्रदेशयोः शीतप्रकोपः अनुमानितः। अपि च क्रिकेट निकषस्पर्धायां भारतीयदलं पराभूय 84,100 धावनाङ्कैः ऑस्ट्रेलियादेशेन जयो लब्धः। इति वार्ताः।